से तेरे वो गंगा मैया विराजे, मुकुट पे चंदा मावो जी। ओम नमः शिवाय शंभु, ओम नमः शिवाय, ओम नमः शिवाय शंभु, ओम नमः शिवाय महादेवा। ओम नमः शिवाय शंभु, ओम नमः शिवाय महादेवा। तेरा डमरू डम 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 बजतो जाए रे। शिवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अघोषराय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्ण परमात्मने नमः। त्वया विनाशाख्या पुण्यकल्याण विद्यिदामिनाय प्रिया नित्यं त्वां च स्वस्तिं ब्रुवन्तु नः। जतो जतः समीहसे ततो नो अभयं कुरु सन्नः। कुरु प्रजाभ्यो भयं नः। वसुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सती पुरन्दराभ्यां नमः। माता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत्कर्मफलदेवताभ्यो नमः। श्रीकाशी विश्वेश्वर साम्ब सदाशिवाय नमः। विश्वे सम्माधवं ढुण्ढिं मन्त्रपाणिं च भैरवं वन्दे काशीमुखां गङ्गां भवानीं मणिकर्णिकां। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं संज्ञानं सर्वकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। संकल्पः हस्ते जलाक्षतपुष्पद्रव्यं चादाय संकल्पः। ॐ विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणोऽन्नी द्वितीये परार्धे विष्णुपदे श्रीश्वेतवाराहकल्पे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गते अविमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते असीवरुणयोर्मध्ये भागीरथ्याः पश्चिमदिग्भागे विक्रमशके बौद्धावतारे वर्षेऽस्मिन् आनन्दनाम्नि संवत्सरे श्रीसूर्ये दक्षिणायने हेमन्तऋतौ महामाङ्गल्यप्रदमासोत्तमे पुण्यपवित्रे शुभे मार्गशीर्षमासे शुक्ले पक्षे दशम्यां शुभपुण्यतिथौ चन्द्रवासरान्वितायां गोत्रः नामधेयो आत्मनः श्रुति स्मृति पुराणों वेदोक्त शास्त्रोक्त फल प्राप्त्यर्थम श्री विश्वेश्वर सांब सदाशिव कृपा प्रसाद द्वारा देशेऽस्मिन् सुख शांति सौमनस्याभिवृद्ध्यर्थम भारतीयानां धर्म बुद्धि लाभार्थम समस्त संसारस्य प्राणिनां कल्याणार्थम कायिक वाचिक मानसिक सांसर्गिक पातक ज्ञाताज्ञात दुरित क्षय द्वारा धर्मार्थ काम मोक्ष पुरुषार्थ चतुष्टय सिद्ध्यर्थम श्री विश्वेश्वर सांब सदाशिव सुप्रसन्नार्थम विशेषतः श्री काशी विश्वनाथ धाम लोकार्पण अवसरे अद्य यथाविधि
भगवता श्री विश्वेश्वरस्य साम्ब सदाशिवस्य यथोपचारैः पूजनं करिष्ये। तत्रादौ निर्विघ्नता परिसमाप्त्यर्थं महागणपति स्मरणं च करिष्ये। लंबोदरं परमसुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रं मुद्गद्दिवाकरदिवोज्ज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। त्वं वैष्णवी शक्तिरनन्तविजया विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भूमिमुक्तिहेतु गणेशाम्बिकाभ्यां नमः। ध्यायेत् नित्यं महेशं रजतगिरिं चारुचनावदनं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगपराभेति हस्तं प्रसन्नं पद्मासीनं समन्तास्फुटममरगणैर्व्याघ्रगित्यं सदानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रमो नमस्ते रुद्रमन्यवौतो नैकवे नमः। बाहुभ्यामुदते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी दयान सर्वा सन्तमया गिरिसन्ताभिजाकसी ध्यानार्थे रत्नसिंहासनार्थे बिल्वपत्रं समर्पयामि। ॐ जामि भुङ्गिरिशन्तहस्ते विभगतये शिवाङ्गिरिप्रतां कुरु माहि पुंसि पुरुषं जगता शिवेन वचसा त्वा गिरिसाक्षात् वदामसि यथा नः सर्वनिजगदयत्मकुसुमना अजगोचदधिपता प्रथमो दैव्यो विगगा अहिंज सर्वाञ्जं भयं सर्वाच्च यातु धान्यो धराचिः परा शुभा असौ जस्ताम्रो अरुणौ तव बृहत् सुमङ्गलः देशैनगो रुद्रा अभितो दिक्षुषिताः सहस्रसो वैखाकुहेडैः एतानि पाद्यार्यात्मनि हस्तानि अपुरात्मनि अर्घ्यं समर्पयामि। पया पृथिव्यां पयोगानि उपयो दिव्यान्तरिक्षे पयोजाः पयस्वतीः प्रदिशः सन्तु मह्यम्। श्रीकाशीविश्वेश्वरसाम्ब सदाशिवाय नमः। पयस्तानं समर्पयामि। पयस्तानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि। ॐ दधिग्रावो अर्कारिघं जिष्णो रसस्य वाजिनः सुरभिनो मुखाकर्णप्रण आयु गुङ्गिवारि गदा। श्रीकाशीविश्वेश्वरसाम्ब सदाशिवाय नमः। दधिग्रावं समर्पयामि। ॐ घृतं मिमिक्षे घृतमस्य यो निघृते घृतं वस्य धाम अनुपधमा वामादय स्वस्वाहा। घृतं घृतवक्षिहव्यं मा मधुपादारिताय ते मधुक्षरन्ति सिन्धवः। माघ्वीर्णः सन्तो खली मधुनतमुतो फसो मधुमत्पार्थिवधूरजः मधुजौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमाम् अस्तु सूर्यः। माघ्वीर्गावो भवन्तु नः अपागुरसंवयसकुं सूर्ये सन्तगुं समाहितम्। अपागुरसस्य यो रसस्तम्भो गृणामुत्तममुपयाम गृहीतो सीन्द्राय स्वाजुष्टं गृणां मेघतेजो निरेन्द्राय त्वाजुष्टतमं मामिति अन्धनुः कपर्दिनो विशल्यो बाणवान् उत अनेशन्नस्य या इघव आभुरस्य निगङ्गधे। अग्गुंसुनाते अग्गुंसुः पृच्छतां परुखा परुः गन्धते सोमभवतु मदाय रसो अच्युतः। श्रीकाशीविश्वेश्वरसाम्ब सदाशिवाय नमः। पयस्नानं दधिस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं पञ्चामृतस्नानं फलोदकस्नानं गन्धोदकस्नानं च समर्पयामि। ॐ शुद्धवाला सर्वशुद्धवालो मणिवालस्त आश्विनाः श्वेताः श्वेताक्षो
नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं प्रतिगृह्यताम् उर्वारुकमिव बन्धनान् मुक्षीयमामुता। गन्धद्वारां दुराधर्षां नित्यकृतां करीश्वरीं ईश्वरीं सर्वभूतानां दामिहोपवये श्रियम्। असौ यो वसपति नीलग्रीवो विलोहितः उदैनं गोपा अर्षन्नुदार्यः सदृष्टो मृडयातिनः। श्रीकाशी विश्वेश्वर साम्ब सदाशिवाय नमः। वस्त्रं यज्ञोपवीतं च समर्पयामि प्राणं च धन्वानस्वमुभयोर्जाम्बाजाश्रते हस्तैकवः पराता भगवो पपां गन्धर्वा अखनस्त्वामिन्द्रस्त्वा बृहस्पते त्वामोघधे सोमो राजा विद्वान् कक्षमाधमुच्यता। श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं लेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे परमौक्तिकं करतले वेणुतले कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली। गोपत्नी परिवेष्टितो विजयते गोपालचूडामणिर्यायुधं जमर्गे कसकसरायुधं माजते मे पुत्रायुधं तान्नो अस्तुर्यायुधं। श्रीसाम्ब सदाशिवाय काशी विश्वेश्वराय नमः। अस्मान्लेपनं समर्पयामि। प्रियायश्च मे नवाश्च मे माखाश्च मे तिलाश्च मे मृगाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे असूराश्च मे रथेन गमन्ताम् विध्यन् धनुः कपर्दिनो विशल्यो बाणवामुता अनेशन्नस्य या इखव आभुरस्य निखङ्गदे माल्यादीनि सुगन्धीनि मालज्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। श्रीकाशी विश्वेश्वर साम्ब सदाशिवाय नमः। नानाविधपुष्पमालाः समर्पयामि। मन्दारमालां गुलजालकालैः कपालमालां चितशेखराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। श्रीसाम्ब सदाशिवाय नमः। नानाविधपुष्पमालाः समर्पयामि। अहिरिव भोगैः पर्जेति वा भुञ्जाय हेतिं परिवादमाना। हस्तगनो विश्वा वायुना निभृतवा पुमानुवाकुंसं परिपातु विश्वाता। नैवेद्यं पुरः संस्थाप्य ॐ अग्निर्देवता पातु देवता सूर्यो देवता चन्द्रमा देवता भगवो देवता रुद्रा देवता विद्या देवता मारुतो देवता विश्वे देवा देवता प्रियंवतिर्देवतेन्द्रो देवता
निरन्तरविभो श्रुतवामभागम् नारायण प्रियमनङ्गमनोहरम् वाराणसी पुरवती भजगेश्वनाथम् तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति काशी विश्वेश्वर साम्ब सदा शिवाय नमः चरणकमलेषु मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि अनेन कृतार्चनेन देशकालादि अनुसारतः यथा ज्ञानेन विहितेन पूजनाख्येन कर्मणा तेन श्री काशी विश्वेश्वर साम्ब सदा शिवादि देवता सांगा सपरिवारा सायुधा सशक्तिका सवाहना सगणा प्रियंतां नमः श्री काशी विश्वेश्वरार्पणमस्तु नमः सर्वैकाराय जगदाधार हेतवे साष्टांगोऽयं प्रणामस्ते प्रणये मया कृतः पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां पार्वतीनाथ सर्वपापहरोहरा आवाहनं न जानामि न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां शिव शङ्कर हर नमः पार्वती पतये हर हर महादेव। दाता की जय, राजा साहब की जय, विश्वनाथ की जय। कलमे मना से संकल्प भगवान विश्वनाथ महादेव करते हैं, जी जी सब कुछ महादेव करते हैं। भगवत कृपा से ही ये संभव हुआ, लेकिन आपने इसका दुविधा उठाया। ये आपकी धर्म परायणता का सर्वोत्कृष्ट उदाहरण है श्री काशी विश्वनाथ धाम। बाबा के आशीर्वाद। પ્રધાનમંત્રી નરેન્દ્ર મોદી માને છે કે આધ્યાત્મિક જાગૃતિ ત્યારે જ આવે જ્યારે ભારત ધાર્મિક અને દૈવીય સ્થાનોનું અભૂતપૂર્વ ગૌરવ પ્રાપ્ત કરે છે અને ધાર્મિક સાંસ્કૃતિક આધ્યાત્મિક કેન્દ્રોની ભવ્યતા પુનઃસ્થાપિત કરવા પર હવે ધ્યાન કેન્દ્રિત કરાઈ રહ્યું છે। મારી સાથે જાણીતા કથાકાર હરેશ જોશીજી જોડાઈ ચૂક્યા છે। હરેશજી, આજે આપણે જોઈ રહ્યા છે આ ભવ્યતાનો વારસો વારાણસી કાશીથી આ સીધા એ દ્રશ્યો જ્યાં ષોડશોપચાર પૂજા વિધિ કરવામાં આવી છે। કોઈ પણ જગ્યા જમીન લવાય છે, સૌપ્રથમ તેનું ભૂમિપૂજન અને ત્યારબાદ સૌથી પહેલા તો જ્યાં ષોડશોપચાર પૂજન વિધિ થઈ છે ગંગામાં ડૂબકી અને ત્યારબાદ આસ્થાની ડૂબકી સાથે જ સૌ કોઈ સનાતન હિન્દુ ધર્મ સાથે જોડાયેલા તમામની આસ્થા અહીંયા જોવા મળી છે। સૌથી પહેલા શું કહેશો આ ષોડશોપચાર પૂજન વિધિ અંગે? આ કોરિડોરના ઉદ્ઘાટન પહેલા શા માટે પૂજા? સનાતન ભારતીય સંસ્કૃતિમાં જ્યારે જ્યારે શુભ કાર્યનો પ્રારંભ કરવામાં આવે છે અને ત્યારે ત્યારે વિશેષ રીતે ભગવત પૂજા અર્ચના કરવામાં આવે। વિશેષતઃ જે સ્થાન ઉપર હોય તે સ્થાનના સ્થાન દેવનું વિશેષ પૂજા અર્ચના કરવામાં આવે છે અને આ જે સ્થાન દેવ છે ભગવાન વિશ્વનાથ, એ તો આખા વિશ્વના નાથ માટે છે, આખા વિશ્વના એ અધિષ્ઠાતા દેવ છે અને વિશેષ કરીને કાશી માટે જ્યારે પ્રધાનમંત્રીજી કાર્યાન્વિત છે અને કાશીની આધ્યાત્મિક ઉર્જા આખા ભારત વર્ષને આધ્યાત્મિક ઉર્જાની અંદર સંચરિત કરે ત્યારે પ્રધાનમંત્રીજીએ ષોડશોપચાર પૂજાથી પ્રારંભ કર્યો છે। હમણાં જ આપણે વેદ મંત્રોની ધ્વનિઓ સાંભળી અને એમાં એક સરસ મજાનું વેદ મંત્ર અથવા તો પૌરાણિક શ્લોકમાં આવ્યું, વારાણસીનાથ મનાથનાથમ શ્રી વિશ્વનાથમ શરણમ પ્રપદ્યે। કાશીની અંદર બિરાજમાન ભગવાન વિશ્વનાથ એ માત્ર કાશીના નાથ નથી પણ વિશ્વના નાથ છે। વારાણસીનાથમ મનાથનાથમ, વારાણસીના નાથ,
મારા નાથ અરે આખા વિશ્વના નાથ એવા વિશ્વનાથના શ્રી ચરણારવિંદમાં પ્રણામ કરું છું। ત્યારે પ્રધાનમંત્રીજી આખા ભારત વર્ષને આધ્યાત્મિક ઉર્જાથી ઉર્જાન્વિત કરવા માટે એ કાશીમાં પધાર્યા છે। ત્યારે તેમણે સૌથી પહેલા ગંગાજીમાં ડૂબકી લગાવી। એટલે એ પણ જાણે છે કે વિશ્વનાથની પૂજા અર્ચના કરવા માટે જઈએ ત્યારે હું શુદ્ધ અને પવિત્ર આત્મા છે અને પવિત્રતાની અંદર એમણે સ્નાન કરી અને ભગવતી ગંગાના ચરણ સ્પર્શ કરી આજ્ઞા લઈ અને પછી વિશ્વનાથજીના દર્શને ગયા। ત્યાં ભારતને આધ્યાત્મિક દ્રષ્ટિએ વૈશ્વિક ગુરુ તરીકે વિશ્વ ગુરુ તરીકે સ્થાપિત કરવાના સ્વપ્નને લઈ અને જ્યારે પ્રધાનમંત્રીજી આગળ વધી રહ્યા છે ત્યારે એમણે સૌથી પહેલા વિશ્વનાથની એ ષોડશોપચાર પૂજા અર્ચના કરી। મને લાગે છે કે આ ષોડશોપચાર પૂજાથી પ્રધાનમંત્રીજી આખા વિશ્વને એક સંદેશો આપવા માંગે છે કે આ જગતની અંદર બધું જ છે, પણ જો આધ્યાત્મિક ઉર્જા નથી તો આપના સાથે કોઈ કાર્ય आप सफलतापूर्वक અને સરળતાપૂર્વક પાર ન કરી શકો। વિશેષતઃ કોવિડ-19 જેવી પરિસ્થિતિ જ્યારે આપણી ઉપરથી પસાર થઈ રહી છે તો એ સમયે પણ આપણને ભગવાન વિશ્વનાથ એ આખા વિશ્વને કોરોના મુક્ત કરે આ જ ઉદ્દેશ્ય સાથે મને લાગે છે કે પ્રધાનમંત્રીજી ત્યાં જગ્યાએ। बिल्कुल आप जोड़ाયેલા રહેશો અમારી સાથે। तो गंगा वासनानी डूबकी लगावी वडाप्रधान नरेंद्र मोदी काल भैरव मंदिरनी पूजा करी, खिड़किया घाट पહોંચ્યા। આ સમગ્ર તેમનો કાર્યક્રમ હાલમાં પણ ચાલી રહ્યો છે। આગળ વધીશું, હાલ રોકાઈશું એક નાનકડા બ્રેક માટે। इसी क्षण का इंतजार, इसी सांस्कृतिक पुनर्जागरण की आवश्यकता राष्ट्र को थी और सांस्कृतिक पुनर्जागरण के स्वरूप में इस समय ये दृश्य है। और आप देख रहे हैं कि ये जो श्रम साधक हैं, आदि योगी के जो श्रम साधक है, जिन्होंने इस महायज्ञ में अपने श्रम का दान किया है, जिन्होंने इस महायज्ञ में अपने पुरुषार्थ का दान किया है, जिनके अहर्निश प्रयासों से अनेक बार चुनौतियां आने के बाद भी देखिए पुष्पांजलि अर्पित कर रहे हैं इन कर्मयोगियों के ऊपर, इन श्रमजीवियों के ऊपर, इन श्रम साधकों के ऊपर। अद्भुत क्षण, समूचे राष्ट्र की ओर से पुष्पांजलि अर्पित कर रहे हैं, इनके कार्यों का अभिनंदन कर रहे हैं। ગુડ મોર્નિંગ ચા સાથે વાઘ બકરી હલ્દી દૂધના શેશે ફ્રી। કાશી વિશ્વનાથ કોરિડોરના લોકાર્પણની વાત જ્યાં સૌથી પહેલા આપણે જણાવી દઈએ કે પ્રધાનમંત્રી મોદીએ વિશ્વેશ્વરનાથની પૂજા આરાધના કર્યા બાદ એક કર્મયોગીઓ જે શ્રમયોગી છે તેઓ પર ફૂલો વર્ષાવવામાં આવી રહી છે, તેમના કામોને બિરદાવવામાં આવી રહ્યું છે। उन्हें पांव पखारा, उसी तरीके से जिस तरीके से उनको श्रम का सम्मान उस समय किया गया था, इस समय लोग अभिभूत हैं और ये सबसे बड़ा सम्मान है, श्रम का सम्मान, प्रतिभा का सम्मान। आप उन श्रमिकों के आंखों में देखिए, बिना कुछ बोले आप सिर्फ उनका आंखों को देखते रहिए, अपने आप वो सब कुछ बयां कर देंगे कि वो कितने संतुष्ट हैं, कितने प्रसन्न हैं अपने महानायक, अपने जननायक, अपने प्रधानमंत्री से मिलके और उनके द्वारा स्वयं एक तरह से प्रोत्साहित होकर के। और पुष्प वर्षा तो देवता भी करते हैं। सबसे बड़ी बात देखिए, कुर्सी हटाकर, आसन हटाकर उनके बीच बैठे, वाह, और ले आइए अपने
और ये परंपरा अपने साथ है बैठाने की। अजय, ये वाह। परंपरा भी है कि बाबा के धाम में किसी और का आसन नहीं होता है और किसी और का आसन वहां विराजमान हो ही नहीं सकता हाँ, है। बताते हैं कि वो यहाँ के कोतवाल भी आसन महाभैरव को ही दे देते हैं। हाँ, तो इस समय देखिए कि कुर्सी हटाकर अपने श्रमजीवियों का सम्मान कर रहे हैं, अपने साधकों का सम्मान कर रहे हैं। हर हर महादेव का उद्घोष हो रहा है। विलक्षण क्षण, अद्भुत दृश्य, जिसमें सभी को साथ लेकर के चलने की जो प्रथा है, जो संकल्प है। हर हर महादेव का उद्घोष, श्रमजीवियों का सम्मान, श्रम का सम्मान, प्रतिभा का सम्मान। अजय, यही प्रधानमंत्री की अदा सबको लुभा लेती है, कनेक्ट कर देती है। जो अपना नहीं उसको भी अपना बना लेती है। ये आंखों में अंतर्दृष्टि देखिए, है, ये अंतर्दृष्टि है, ये दूरदृष्टि है, ये सहजता से हृदय को छू लेने की प्रवृत्ति है। ये सरलता, सहजता सब में सुलभ नहीं होती। और जो अंतर्दृष्टि है कि जिन्होंने अपना श्रम लगाकर, समय लगाकर इस महायज्ञ में अपना पूरा जीवन, कोविड की 2-2 चुनौतियों के बीच भी हर दिन काम चलता रहा, उनको प्राथमिकता देना, उनको प्राथमिकता देना और बाबा के धाम में बाबा के जलाभिषेक के बाद पुष्पाभिषेक करना हमारे श्रमजीवियों का अद्भुत, विलक्षण। संतों से अनुरोध है, हाथ उठाकर उन्हें आशीर्वाद दे। बहुत बहुत स्वागत, अभिनंदन और वंदन माननीय प्रधानमंत्री महोदय आपका। और अब मैं हम सब की भावनाओं को स्वर देने के लिए आमंत्रित कर रही हूं धर्मार्थ कार्य मंत्री डॉक्टर नीलकंठ तिवारी जी को कि वो आएं और अतिथियों का स्वागत करें। हर हर महादेव। आज इस ऐतिहासिक पल के संकल्पकर्ता, रचनाकर्ता, इस सोच को विकसित करने के लिए संकल्प लेकर के श्री विश्वनाथ धाम के परिकल्पना करने वाले विश्व के सबसे लोकप्रिय नेता, भारत के यशस्वी प्रधानमंत्री, काशी के आदरणीय सांसद श्रीमान नरेंद्र भाई मोदी जी, कार्यक्रम में उपस्थित आदरणीय राज्यपाल जी।